प्रयागाष्टकम्। श्रीगणेशाय नमः। मुनयः ऊचुः सुरमुनिदितिजेन्द्रैः सेव्यते योस्ततन्द्रैः गुरुतरदुरितानां का कथा मानवानां। स भुवि सुकृतकर्तुर्वाञ्छितावाप्तिहेतुः जयति विजितयागस्तीर्थराजः प्रयागः। श्रुतिः प्रमाणं स्मृतयः प्रमाणं पुराणमप्यत्र परं प्रमाणं। यत्रास्ति गंगा यमुना प्रमाणं स तीर्थराजो जयति प्रयागः। न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तारकज्ञानगुरोरपेक्षा स तीर्थराजो जयति प्रयागः। चिरं निवासं न समीक्षते यो ह्युदारचितः प्रददाति चक्रमात्। यः कल्पिताथांश दधाति पुंसः स तीर्थराजो जयति प्रयागः। यत्राप्लुतानां नयमो नियन्ता यत्र स्थितानां सुगति प्रदाता यत्राश्रितानाम् अमृत प्रदाता स तीर्थराजो जयति प्रयागः। पुर्यः सप्त प्रसिद्धाः प्रतिवचनकरीस्तीर्थराजस्य नार्यो नैकट्यां मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम्। सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदानेन युक्ता येन ब्रह्माण्डमध्ये सजयति सुतरां तीर्थराजः प्रयागः। तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले व्रतावली दक्षिणपादमूले च तीर्थराजो जयति प्रयागः। आज्ञापि यज्ञाः प्रभवोऽपि यज्ञाः सप्तर्षिसिद्धाः सुकृतानभिज्ञाः विज्ञापयन्तः सततं हि काले स तीर्थराजो जयति प्रयागः। सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वटैकसाक्षात् तीर्थराजो जयति प्रयागः। तीर्थराजप्रयागस्य माहात्म्यं कथयिष्यति शृण्वतः सततं भक्त्या वाञ्छितं फलमाप्नुयात् इति श्रीमत्स्यपुराणे प्रयागराजमाहात्म्याष्टकं समाप्तम्।